सुवर्णवर्णसुन्दरं स्थितैकदन्तबन्धुरं गृहीतपाशमङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनं भुजङ्गमोपवीतिनं प्रफुल्लवारिजासनं भजामि सिन्दुराननम् किरीटहारकुण्डलं प्रदीप्त बाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम् प्रभातसूर्यसुन्दराम्बरद्वयप्रदारिणं सरत्नहेमनूपुरं प्रशोभिताङ्घ्रिपङ्कजम् सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणप्रमोदितम् कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणम् विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शने च या समर्पितं पराशया निरन्तरं सुरासुरैः सुपुत्रवामलोचनै महामकेष्टमिष्टकर्मसु भजामि तुन्तिलम् मदौगलुब्धचञ्चलार्कमञ्जगुञ्जितारवं प्रदुब्धचित्तरञ्जकं प्रमोदकर्णचालकम् अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमाशुकामदं स्तोत्रं पठेदेतदजस्रमादरात् पुत्री कळत्रस्वजनेषु मैत्री पुमान् भवेत् एकदन्तवरप्रसादात्।